ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य वयं प्रथमे प्रकरणे संज्ञाप्रकरणे स्मः। अस्मिन् प्रकरणे अस्माभिः तत्र गतपाठः त्रयोविंशः पाठः पठितः। तस्मिन् त्रयोविंशे पाठे तत्र इति सूत्रमादाय कश्चन विचारः कृतः, क्रियमाणश्च वर्तते। तत्रैव इति सूत्रस्य यः अर्थः विवृतं निरूप्य अथवा विवृतम् अनूद्य संवृतः अनेन विधीयते इति योऽयं सूत्रार्थः वर्तते, तस्य सूत्रार्थस्य निष्पत्तिः कथं जायते नाम एषः ह्रस्वः अकारः प्रयोगदशायां संवृतः प्रक्रियाव्यवहारवेलायां तु अर्थात् प्रक्रियादशावेलायां तु विवृतः भवति इति एषः विषयः कथं ज्ञायते इत्येतन्निमित्तं पाणिनेः आचार्यस्य अतीव विशिष्टा काचित् व्यवस्था अस्माभिः पठ्यमाना वर्तते। सा च व्यवस्था पूर्वत्रा सिद्धम् इति सूत्रेण उच्यमाना वर्तते। नाम असिद्धत्वविधानम् एतेन सूत्रेण क्रियते। तत्र अस्माभिः पूर्वत्रा सिद्धम् इत्यस्य सूत्रस्य पदविभागः दृष्टः। इदम् अधिकारसूत्रं भवति इति चर्चितम्। अधिकारलक्षणम् अस्माभिः पठितं। तत्र च अस्य सूत्रार्थः अस्माभिः वाक्यद्वयेन दृष्टः। सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा भवति, तस्य एकम् उदाहरणम् अस्माभिः दृष्टं। हरे इह तत्र अयादेशात् परं शाकल्यलोपानन्तरं च हर इह इत्यवस्थायां गुणः न भवति। हर इह इत्यत्र आदगुणः इत्यस्य प्रवृत्तिः न भवति असिद्धत्वात्। नाम शाकल्यलोपस्य आदगुणः इति सूत्रस्य दृष्ट्या असिद्धत्वात्। तर्हि सः आदगुणः इति सूत्रं शाकल्यलोपमेव न पश्यति, शाकल्यलोपमेव न पश्यति इति कृत्वा तत्र यः विद्यते वर्णः य इति वर्णः, सः वर्णः तथैव तत्र तिष्ठति आदगुणः इति सूत्रदृष्ट्या। अतः अकारात् परे इकारः न लभ्यते इति कृत्वा गुणः न भवति, आदगुणः मध्ये यकारम् एव पश्यति। अतः तत्र हर इह इत्येव रूपं भवति, हरेव इति रूपं न भवति। ततश्च सूत्रार्थस्य अपरं वाक्यम् अस्माभिः पठितं। त्रिपाद्याम् अपि पूर्वं प्रति परशास्त्रम् असिद्धं, परं शास्त्रम् असिद्धं भवति इति। एवञ्च तत्र त्रिपाद्यामपि अस्माभिः काचित् विशिष्टा व्यवस्था वर्तते। यथा विशिष्टा व्यवस्था काचित् अस्माभिः दृष्टा। का सा व्यवस्था इति चेत् यथा सपादसप्ताध्यायी या वर्तते तद्दृष्टौ त्रिपादी असिद्धा वर्तते, साक्षात् तद्वत् त्रिपाद्यामपि यत् पूर्वं शास्त्रं वर्तते तत् शास्त्रं, तस्य शास्त्रस्य कृते उत्तरोत्तरं विद्यमानं शास्त्रं यद्भवति तत् शास्त्रम् असिद्धं भवति, तत् शास्त्रं नास्ति इत्येव। तस्य च उदाहरणम् अस्माभिः दृष्टं। किं वुक्तम् इति। तत्र किम् उ इत्यवस्थायाम् उ स्थाने व इति आदेशः कृतः भवति। स च व इति आदेशः मय उयो वो वा इत्यनेन सूत्रेण कृतः भवति। मय उयो वो वा इति सूत्रं तु मोनुस्वारः इति सूत्रस्य दृष्टौ नास्ति एव। अतः नास्ति इति कृत्वा तेन विहितं वत्वम् अर्थात् वकारादेशोऽपि नास्ति इति कृत्वा तत्र यः नाम
मोनुस्वारः इति सूत्रस्य तत्र प्रवृत्तिः न भवति। मकारस्य स्थाने अनुस्वारो न भवति। कुतः? यतः उ स्थाने व यः विहितः एतेन मयोगो वा इत्यनेन सूत्रेण सः वकारः एव मोनुस्वारः इत्यस्य दृष्टौ नास्ति। मोनुस्वारः इति मकारस्य स्थाने अनुस्वारं तदैव कर्तुं शक्नोति यदा तत्र मकारात् परे हल् भवति अथवा व्यञ्जनं भवति। मकारात् परतः सः वरूपं व्यञ्जनम् एव न पश्यति, सः तु उ-रूपं स्वरम् एव पश्यति इति कृत्वा तस्य मकारस्य स्थाने अनुस्वारो न भवति इति कृत्वा सः मकारः तथैव तिष्ठति। अतः किम् उक्तम् इति उदाहरणं सिद्धं भवति। समीचीनम्। इति एतावान् विषयः मया व्याख्यायां प्रवेशात् पूर्वं भवतां कृते वक्तव्यः इति आदौ एव अभ्रमाय अयं विषयः उक्तः। अयं विषयः भवद्भिः अवगतः अपि स्यात् इति अहं भावयामि। इदानीम् अस्माभिः व्याख्यायां प्रवेष्टव्यं वर्तते। व्याख्यायाः अन्तिमा पङ्क्तिः अस्माभिः पठिता आसीत्। उपरितनं तु कृत्सनं सूत्रजालं त्रिपादी इति व्यवह्रियते इति स्थितिः। एतावत्पर्यन्तम् अस्माभिः पठितं। ततः अग्रे इदानीं वयं विचारयामः। इदानीं सामान्या काचित् कल्पना अथवा पूर्वत्र सिद्धम् इति सूत्रस्य स्वरूपं, तस्य अर्थः यः अस्माभिः दृष्टः, तस्य उदाहरणम्, एतत् सर्वम् अस्माकं बुद्धौ अस्ति। अतः वयं व्याख्यात्रा अत्र प्रस्तूयमानं यद् विवरणं वर्तते तस्य विवरणस्य वयम् अवगमनं निश्चयेन कर्तुं शक्नुमः। समीचीनम्, अस्तु, भवतु। तत्र किमुच्यते अग्रे इति चेत् तद् द्रष्टव्यमस्ति। ततः पूर्वम् अहम् एतदपि अत्र वक्तुम् इच्छामि यत् इदानीम् अस्माकं 24तमः पाठः अथवा 24 पाठः संज्ञाप्रकरणस्य आरब्धः भवति। भवतु, पश्यन्तु अग्रिमां पङ्क्तिं। तत्र यदि इदं सूत्रं स्वतन्त्रविधिः स्यात् तदा इतः पूर्वस्मिन् शास्त्रे प्रवर्तमाने उपरितनं शास्त्रम् असिद्धं स्यात् इति अर्थः लभ्यते। मया पूर्वत्र इत्यस्य कः अर्थः उक्तः भवतां कृते गतपाठे? पूर्वस्मिन् इति अर्थः खलु तत्र उक्तः। नाम पूर्वस्मिन् शास्त्रे प्रवर्तमाने सति इति तस्य अर्थः भवति, अथवा पूर्वस्मिन् शास्त्रे सति इति। अग्रे यद् वर्तते, नाम इतः ऊर्ध्वं यत् शास्त्रं वर्तते तत् असिद्धं भवति इति। अतः एव अयम् अर्थः आगतः खलु। कः? सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा इति इत्यर्थः अतएव खलु आयातः। तर्हि अस्तु, भवतु। नाम अत्र किं कथयितुम् इच्छति? नाम यदि इदं सूत्रं कश्चन स्वतन्त्रविधिः स्यात्, नाम अधिकारः न स्यात् परन्तु कश्चन स्वतन्त्रः अयं विधिः इति चिन्तयेम। तत्र आदेशादिविधायकं यत् सूत्रं भवति, आदेशः, आगमः अथवा कस्यचित् स्थाने कस्यचित् वर्णस्य विकारः, लोपः इत्यादि आदेशविधायकानि सूत्राणि विधिसूत्राणि भवन्ति। तद्वदेव यद्यपि विधिसूत्रं यत्र आगमिष्यति तत्र अहं विस्तरेण वक्ष्यामि। यथा इको यणचि इति विधिसूत्रम् अस्ति। नाम इकः स्थाने यण इति आदेशः क्रियते इति विधिसूत्रं तद्वर्तते। अतः अत्र किं कथयति? नाम यदि नाम इदं पूर्वत्र सिद्धम् इति सूत्रं, यदि इदं सूत्रं किं सूत्रं? पूर्वत्र सिद्धम् इति सूत्रं। स्वतन्त्रः विधिः स्यात्, स्वतन्त्रविधिः यदि इदं सूत्रं स्यात् तदा इतः पूर्वस्मिन् शास्त्रे प्रवर्तमाने, अर्थात् सपादसप्ताध्याय्यां प्रवर्तमानायाम् उपरितनं शास्त्रम् असिद्धं स्यात्। नाम ततः ऊर्ध्वं या अवशिष्टा त्रिपादी वर्तते तत् शास्त्रम् असिद्धं स्यात् इति अर्थः लभ्येत। यद्यपि अयमेव अर्थः अस्माभिः उपरि पठितं। कः? सूत्रार्थस्य प्रथमे वाक्ये अस्माभिः कः अर्थः पठितः? पश्यन्तु। तेन सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा इति।
यद्यपि अयमेव अर्थः अस्माभिः उपरि पठितः वर्तते, समीचीनं। परन्तु एतावान् एव अर्थः लभ्येत यदि वयम् एतत् पूर्वत्र सिद्धम् इति सूत्रं स्वतन्त्रः विधिः इति कथयामः अधिकारः इति न यदि कथयेम तर्हि किं कथयति? उपरितनं शास्त्रम् असिद्धं स्यात् इति इत्यर्थः लभ्येत। कथयति ततश्च सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इति पर्यवस्येत्, नाम एतस्य एव सूत्रार्थस्य पर्यवसानं स्यात्, नाम उपलब्धिः एतावतः एव सूत्रार्थस्य स्यात् इति। तेन किम् अग्रे कथयति? एवं सति यदि एवमेव तत्र अर्थः स्यात्, नाम एतावान् एव यदि अर्थः स्यात् तर्हि कथयति त्रिपाद्याम् अपि पूर्वं शास्त्रं प्रति परं शास्त्रम् असिद्धम् इति अर्थो न लभ्येत, न वा? अस्माभिः सूत्रार्थे वाक्यद्वयं पठितं, तेन सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा इत्येकं, ततः त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति अपरः अर्थः खलु लब्धः। यदि वयं पूर्वत्रासिद्धम् इति कश्चन स्वतन्त्रः विधिः वर्तते, नायम् अधिकारः, एषः एकः स्वतन्त्रः विधिः वर्तते, एषः विधिः तादृशः विधिः वर्तते यत् असिद्धत्वं करोति। नाम एतावत्पर्यन्तं सपादसप्ताध्यायी या वर्तते तस्यां सपादसप्ताध्याय्यां प्रवर्तमानायां ततः ऊर्ध्वम् अग्रिमा त्रिपादी या वर्तते सा असिद्धा भवति इति एतावानेव अर्थः यदि लभ्येत तर्हि अपेक्षितस्य तत्र शब्दानुशासनस्य का गतिः? अपेक्षितस्य शब्दानाम् अन्वाख्यानकार्यस्य का गतिः? किम् उक्तम्, अर्थात् मम अभिप्रायः किम् उक्तम् इत्यादीनां प्रयोगाणां का गतिः? कथं तेषाम् अन्वाख्यानं स्यात्? नाम एषः अर्थः एव न लप्स्यते। कः अर्थः? एवं सति त्रिपाद्यामपि पूर्वं शास्त्रं प्रति परं शास्त्रम् असिद्धम् इति अर्थः न लभ्येत। कदा न लभ्येत? यदि अयं स्वतन्त्रः विधिः स्वीक्रियते अस्माभिः तदा इति। तेन किं स्यात्? तेन अग्रे एतत् स्यात्। अग्रिमां पङ्क्तिं पश्यन्तु। तथा सति किम् उक्तम् इत्यत्र मोनुस्वारः इति शास्त्रं त्रैपादिकं प्रति मय उयो वो वा इति उवत्वशास्त्रं त्रैपादिकं न असिद्धं स्यात्। अयं च विचारः मया भवतां कृते बोधितः अस्ति। विस्तरेण भवद्भिः एतस्य रूपसिद्धिः कृता वर्तते। अतः एतस्याः पङ्क्तेः अवगमनाय अधुना भवतां क्षणात्मकस्यापि कालस्य अपेक्षा नास्ति। अस्तु, क्षणात्मकस्य इति मया लक्षणया उच्यते, नाम न्यूनः एव कालः अपेक्षितः, यद्यपि क्षणात्मके काले तु एषा पङ्क्तिः अपि न पठितुं शक्यते। अस्तु, भवतु। तर्हि पुनः दृश्यतां पङ्क्तिः। तथा सति नाम यदि अयम् अर्थः न लब्धः। कः अर्थः न लब्धः? त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात् इति यदि अर्थः न यदि लब्धः, अयम् अर्थः कदा न लभ्येत? यदि पूर्वत्रासिद्धम् एतत् सूत्रं वयं स्वतन्त्रः विधिः अयम् इत्येव यदि स्वीकुर्याम, अधिकारसूत्रम् इदं नास्ति इति यदि न कथयेम, तर्हि अपरः अर्थः यः अस्ति त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं, तदा अयं क्लेशः स्यात्। तथा चेत् त्रिपाद्यां यद्रूपम् अस्माभिः साधितं किम् उक्तं तत्र उ स्थाने मय उयो वो वा इत्यनेन सूत्रेण उ स्थाने व इति आदेशः कृतः। सः व इति आदेशः मोनुस्वारः इत्यस्य त्रिपाद्यां पूर्वं विद्यमानस्य सूत्रस्य दृष्टौ असिद्धः न स्यात्। तर्हि सः आदेशः यदि असिद्धः न स्यात् तर्हि मोनुस्वारः किम् इत्यत्र मकारात् परतः व इति हलं पश्येत्। व इति हलं यदि पश्येत् तर्हि मकारस्य स्थाने अनुस्वारः स्यात्। मकारस्य स्थाने यदि अनुस्वारः स्यात् तर्हि किम् उक्तमिति अनिष्टः प्रयोगः स्यात्। अपेक्षितः यः प्रयोगः वर्तते किम् उक्तम् इति सः प्रयोगः न लभ्येत। अतः तस्यापि लाभः यथा भवतु तदर्थम् अस्माभिः त्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति अर्थः
स्वीकर्तव्यः इति अर्थः निर्णेतव्यः स च अर्थः तदैव निर्णेतुं शक्यते यदि पूर्वत्रासिद्धम् इत्यस्य सूत्रस्य अधिकारसूत्रत्वम् अस्माभिः स्वीक्रियेत न तु स्वतन्त्रविधिसूत्रत्वं तस्य स्वीक्रियेत। एवं खलु? अतः भवताम् एषा पङ्क्तिः स्पष्टा स्यात्। तथा सति किम् उक्तं किम् उक्तम् इत्यत्र मोनुस्वारः इति शास्त्रं त्रैपादिकं प्रति मयौयो वो वा इति वत्वशास्त्रं त्रैपादिकं न असिद्धं स्यात् इत्यत आह। नाम मोनुस्वारः इत्यपि त्रैपादिकम् अस्ति, मयौयो वो वा इत्यपि त्रैपादिकम् अस्ति। त्रैपादिकद्वये प्रथमस्य त्रैपादिकस्य मोनुस्वारः इत्यस्य दृष्टौ अग्रे परतः विद्यमानं यत् त्रैपादिकं वर्तते मय उयो वो वा तस्य त्रैपादिकस्य असिद्धत्वं न स्यात् इति। नाम तत् त्रैपादिकम् असिद्धं न, त्रिपाद्यां भवन् त्रैपादिकं तत् त्रैपादिकम् असिद्धं न स्यात्, अपेक्षितं तु तस्य असिद्धत्वमेव इत्यतः आह। किम् आह? तत् पश्यन्तु। अधिकारोऽयं नाम अयम् अधिकारः वर्तते इत्युक्तं खलु उपरि। अधिकारस्य च लक्षणं मया गतपाठे एव भवतां कृते उक्तम् अस्ति। अतः तादृशान् विषयान् ये विषयाः अत्र व्याख्यायाम् अनुक्ताः सन्ति तान् विषयान् भवन्तः लिखन्तः भवन्ति, एकत्र स्वस्मरणाय सङ्कलनं कुर्वन्तः भवन्ति इति अहं विश्वसिमि। यतः केचन विषयाः तादृशाः भवन्ति ते गुरुपरम्परया लभ्यन्ते। यद्यपि अहं तु पूर्वमेव कृतवान् अस्मि, आवयोः तु अत्र गुरुशिष्यसम्बन्धः नास्ति, आवयोः तु अत्र सहाध्यायित्वावच्छिन्नसम्बन्धः वर्तते इत्येव अवगच्छन्तु। वयं सर्वेपि मिलित्वा अत्र ग्रन्थं पठन्तः स्मः। तथापि अस्माभिः यद् अस्माकं गुरूणां सकाशात् यत्किञ्चित् अर्जितं तत् सर्वेषां सकाशात् गच्छतु, सर्वे तस्य अक्लेशं विना आयासं तस्य प्राप्तिं कुर्युः इति कृत्वा अयं यत्नः भवतां श्रोतॄणां सहयोगेन क्रियमाणः वर्तते। अस्तु, तर्हि किमुच्यते? त्रैपादिकं नासिद्धं स्यात् इत्यत आह। किमाह? अधिकारोऽयं मूले उक्तं खलु, अधिकारः अयं नाम अधिकारसूत्रमिति वर्तते। पुनः अधिकारस्य लक्षणम् अथवा अधिकारः नाम किम् इति अधिकारः नाम कः इति अयमपि कथयन् अस्ति। किं कथयति पश्यन्तु। अधिक्रियते उपरितनसूत्रजालशेषत्वेन पठ्यते इत्यधिकारः इति। एवं किल? नाम अधिक्रियते अनेन इति अधिकारः इति। तत्र इतोपि स्पष्टीक्रियते। नाम उपरितनसूत्रजालशेषत्वेन पठ्यते, नाम अवशिष्टः सूत्रभागः, शिष्टः नाम अवशेषः वर्तते यस्य सूत्रभागस्य, तस्य अवशेषेण यदा पाठः क्रियते इति अधिकारः। नाम अयम् अधिकारः भवति इति। नाम तत्र यः अधिकारः वर्तते तेनैव उपरितनसूत्रजालं यद्वर्तते तज्जालं शेषत्वेन पठ्यते। नाम सः अधिकारः, अभिप्रायः कः अत्र? सः अधिकारः तस्मिन् सर्वस्मिन् अपि सूत्रे सङ्क्रान्तः भवति, सर्वत्रापि सः गच्छति। क्व यावत् गच्छति? यावत् पर्यन्तं तस्य अधिकारस्य परिधिः निश्चितः भवति, अवधिः निश्चितः भवति, अथवा सीमा निश्चिता भवति। तावत् पर्यन्तं सर्वाणि अपि सूत्राणि शेषत्वेन तत्र शेषत्वेन यानि सूत्राणि अवशिष्टानि भवन्ति तस्मिन् अधिकारे तत्र तस्य अधिकारसूत्रस्य प्रवृत्तिः भवति, सङ्क्रमणं भवति इत्यर्थः। कथयति अग्रे। कर्मणि घञ् नाम तत्र अधि उपसर्गपूर्वकात् डुक्रियकरणे इत्यस्मात् धातोः कर्मार्थे घञ् प्रत्ययः भवति। कर्मणि घञ् केन सूत्रेण भवति? अयं सर्वोऽपि विषयः कृदन्तप्रकरणस्थः। अतः वयं कृत्प्रकरणे इदं पठिष्यामः। समीचीनं। तर्हि कर्मणि घञ् प्रत्ययः भवति। ततः रूपं लभ्यते।
अधि कृ घय घयः अ अवशिष्यते अधि कृ अ घय ङित् अस्ति इति कृत्वा एकं सूत्रम् अपि अस्माभिः अग्रे पठिष्यते अचोण्यणिति अचोण्यणिति इत्यनेन सूत्रेण कृ इत्यस्मिन् धातौ यः ऋ वर्णः वर्तते तस्य वर्णस्य स्थाने आर् इति वृद्धिः विधीयते आर् इति आगच्छति आर् उरणरपरः इति सूत्रसाहाय्येन तत्र आ इति वृद्धिवर्णः रपरः सन्नेव आगच्छति अतः का स्थितिः जायते अधि क आर् अ अधिकार सुप्रत्ययः सस्य रुत्वे विसर्गे सति अधिकारः इति सिद्ध्यति कथं तत्र पुंस्त्वम् एव उच्यते पुल्लिङ्गता एव कुतः उच्यते इत्येतत् अग्रे लिङ्गानुशासनस्य सूत्रं दर्शयति किं घञ्जबन्ताः पुंसि नाम घञ् अच् अप् एतदन्ताः ये वर्तन्ते शब्दाः ते पुल्लिङ्गे भवन्ति इति सूत्रकारेण महर्षिणा पाणिनिना तस्तदीये ग्रन्थान्तरे लिङ्गानुशासनम् इत्याख्ये तत्र एषः नियमः उक्तः वर्तते पाणिनेः पञ्चाङ्गं प्रसिद्धम् अस्ति इति वयं जानीमः एव तत्र पाणिनीयशिक्षा भवति धातुपाठः भवति सूत्रपाठः भवति गणपाठः भवति अपि च पाणिनीयलिङ्गानुशासनं भवति इति अखिलं समग्रं व्याकरणं पाणिनेः भवति अस्तु ततः नाम पुल्लिङ्गे भवति अधिकारशब्दः इति अग्रे कथयति अयमिति तदपेक्षया पुल्लिङ्गनिर्देशः इति नाम उपरि मूले यद् अयम् इति प्रयुक्तं पश्यन्तु मूले किं प्रयुक्तम् अधिकारोऽयं तर्हि अयम् इति तदपेक्षया पुल्लिङ्गनिर्देशः नाम अधिकारः इति शब्दः पुल्लिङ्गे वर्तते अतः पुल्लिङ्गतायाः अपेक्षया अत्र पुल्लिङ्गस्य निर्देशार्थं तत्र अयम् इति विशेषणं प्रयुक्तं वर्तते नाम पुल्लिङ्गे एव अयम् इति तत्र प्रयुक्तः वर्तते नाम अधिकारशब्दः पुल्लिङ्गे वर्तते इति इतोपि स्फोरणाय तत्र अयं शब्दः प्रयुक्तः इति भावः समीचीनम् अग्रे कथयति इदं सूत्रम् उपरितनसूत्रेषु अनुवृत्त्यर्थम् एव नाम इतः उपरि यानि सूत्राणि वर्तन्ते तेषु सूत्रेषु सर्वत्र अनुवृत्तिः भवतु नाम पादान्तं यावत् अ इति सूत्रं यावदपि अस्य अनुवर्तनं भवतु कस्य पूर्वत्र सिद्धम् इत्यस्य अतः तदर्थमेव कथयति नाम तदर्थमेव इदं सूत्रम् अग्रे कथयति न तु स्वतन्त्रविधिः इति यावत् नाम स्वतन्त्रविधिः एषः नास्ति स्वतन्त्रः यदि विधिः स्यात् अयं तर्हि इतः अग्रे नाम पूर्वत्रासिद्धम् इत्यतः अग्रे विद्यमानेषु सूत्रेषु अपि अस्य सम्बन्धः न स्यात् परन्तु पूर्वत्रासिद्धम् इति सूत्रात् परम् अपि प्रतिसूत्रम् अस्य सूत्रस्य सम्बन्धः अपेक्षितः किमर्थम् अपेक्षितः यतः तत्र विद्यमानम् अपि प्रत्येकं सूत्रं स्वस्मात् अग्रिमं प्रपञ्चम् अविद्यमानम् एव अवगच्छेत् ततः अग्रे किमपि नास्ति असिद्धम् एव अवगच्छेत् तदर्थम् अत्र अस्य सूत्रस्य स्वतन्त्रविधित्वं स्वीकर्तुं न शक्यते अधिकारत्वं स्वीकर्तुं शक्यते अधिकारत्वमेव स्वीकर्तव्यं कथं स्वीकर्तव्यं व्याख्यानात् स्वीकर्तव्यं व्याख्यानं किम् अस्ति व्याख्यानमस्ति ते प्रयोगाः ये आचार्येण दृष्टाः वर्तन्ते तेषां प्रयोगाणां पूर्वत्रासिद्धम् इत्यस्य असिद्धत्वप्रवृत्त्या एव सिद्धिः जायमाना वर्तते यथा च अस्माभिः किम् उक्तम् इति दृष्टम् इति तु एकम् उदाहरणं दृष्टं सद्यः तु भवन्तः यदा पूर्वत्रासिद्धम् इति प्रपञ्चम् इति आकरप्रपञ्चं नाम समुद्रप्रपञ्चं यथा अग्रे भवन्तः प्रवेक्ष्यन्ति तथा भवद्भिः ज्ञास्यते अरे सः ऋषिः सामान्यः नासीत् यस्य ऋषेः तथा काचित् विशिष्टा कल्पना येन सह सर्वेषामपि शब्दानां कथं सः सङ्कलनं कृत्वा कथं युगपत् सर्वान् शब्दान् स्वीकृत्य तेषाम् अन्वाख्यानाय सः एकं तादृशं निर्दुष्टं नियमं रचितवान् येन सर्वेषामपि शब्दानाम् अन्वाख्यानं साधुत्वं च जायमानं वर्तते मित्राणि तस्य एव परिणामः अयं
यत्र यद्वयम् अद्य स्वाभिमानेन कथयामः यत् अस्माकं संस्कृतभाषा अक्षुण्णा भाषा, निर्दुष्टा भाषा, सहस्रेभ्यः वर्षेभ्यः अविकृता भाषा वर्तते, तत्र एकः यदि आचार्यः पाणिनिः न भविष्यत् तर्हि अन्यासां भाषाणां यथा अस्तित्वं समाप्तिं गतम् अथवा विकृतयः तत्र असकृत् अनुदिनं च दृश्यन्ते, तादृश्यः विकृतयः अस्माकं संस्कृतभाषायामपि अभविष्यन्। परन्तु तादृशस्य ऋषेः तपसः अयं परिणामः यत् तेन अस्माकं कृते अक्षुण्णं वैदिकवाङ्मयं संरक्ष्य प्रदत्तं वर्तते। भवतु नाम अग्रे पश्यन्तु, नाम न तु स्वतन्त्रविधिः इति यावत्, नाम एषः स्वतन्त्रः विधिः नास्ति इति अग्रे कथयति। मय उञो वो वा इति सूत्रे पूर्वत्रा सिद्धम् इत्यनुवर्तते। एषः विषयः भवद्भिः पठितम् अस्ति, एषः नाम अयं विषयः भवद्भिः पठितः वर्तते। एषः व्याख्याता नाम तत्र अधिकारसूत्रत्वे स्वीकारे तत्र कथं व्यवस्था भवति इति कथयन् अस्ति। नाम यत्र तेन किम् उक्तम् इत्यत्र समस्या उत्पादिता, नाम अत्र अनुस्वारः स्यात् इति तन्न भवति इति कथयति। मय उञो वो वा इति सूत्रे पूर्वत्रा सिद्धम् इति अनुवर्तते, सर्वत्र अनुवर्तते इत्युक्तमेव खलु। नाम पूर्वत्रा सिद्धम् इत्यतः अग्रे इति सूत्रं यावत् सर्वत्र अस्य अनुवर्तनं वर्तते, अत्रापि अस्ति एव। कुतः? अधिकारवशात्। ततश्च अग्रे गते, ततश्च मयः परस्य उञो वो वा स्यात् इति अर्थः वर्तते। कस्य अर्थः वर्तते? मय उञो वो वा, नाम तत्र तद् किम् उक्तम् इत्यत्र मयि कः? मय प्रत्याहारस्थः वर्णः वर्तते किम् इत्यस्मिन् विद्यमानः मकारः। ततः परस्य उञः, उञ् कः? उञ् अर्थात् उञ् इति निपातस्य यः अकारः अस्माभिः स्वीकृतः सः, तस्य उञः स्थाने व इति स्यात् इति खलु उच्यते। तर्हि सः व भवति इति विकल्पेन स्यात्, वा स्यात् इति। अत एव पक्षे तत्र किमु उक्तम् इत्यपि खलु प्रयोगः अस्माभिः दृष्टः। नाम एषा व्यवस्था विकल्पेन अस्ति, यद्यपि मूले तु सूत्रम् अस्माभिः अग्रे इदं विस्तरेण पठिष्यते। समीचीनम्। अग्रे किं कथयति तत् पश्यन्तु। इदं शास्त्रं पूर्वत्रा सिद्धम् इति तदेकवाक्यं सम्पद्यते। तत्र तदेकवाक्यत्वं सम्पद्यते इत्यपि पाठभेदः अस्ति इति पादटिप्पण्याम् अधः लिखति सम्पादकः। अस्तु, उभयथापि बोधः भवितुमर्हति, बोधयामि। इदं शास्त्रं नाम मय उञो वो वा पूर्वत्रा सिद्धम् इति, नाम इदं शास्त्रं पूर्वत्रा सिद्धम् इति तदेकवाक्यं सम्पद्यते अथवा तदेकवाक्यत्वं सम्पद्यते। नाम तत्र मय उञो किं सूत्रं? मय उञो वो वा इति यत् शास्त्रं वर्तते तत् शास्त्रं पूर्वत्रा सिद्धम् अस्ति इति एकवाक्यत्वं सम्पद्यते इति अभिप्रायः पङ्क्तेः। इदं शास्त्रं किं शास्त्रं? मय उञो वो वा इति एतत् शास्त्रं पूर्वत्रा सिद्धम् अस्ति इति एकं वाक्यं सम्पद्यते अथवा एकवाक्यत्वं सम्पद्यते। पाठभेदेन अपि चर्चां यदि कुर्मः तर्हि एकवाक्यत्वं सम्पद्यते। नाम इदं शास्त्रं मय उञो वा इति, नाम मय उञो वो वा इति सूत्रपठनसमये इतः पूर्वस्मिन् यद्वर्तते, इतः पूर्वस्मिन् प्रवर्तमाने, पूर्वस्मिन् कस्मिन् प्रवर्तमाने इति चेत् पूर्वस्मिन् मोनुस्वारः इति सूत्रे प्रवर्तमाने। पूर्वत्र एतेन खलु अयमर्थः लभ्यते, सतिसप्तमी तत्र वर्तते। पूर्वत्र इति त्रलन्ते अपि सतिसप्तमी एव वर्तते। पूर्वस्मिन् शास्त्रे प्रवर्तमाने, अपि च क्षन्तव्यः, सतिसप्तमी का इति भवतां जिज्ञासा यदि स्यात् तर्हि प्रतीक्षणीयं, कारकप्रकरणं यावत् प्रतीक्षन्तां, तत्र स्पष्टी भविष्यति। सामान्येन कदाचित् श्रुतं स्यात्, यदि तर्हि बुद्धौ स्थापयन्तु। भवतु
अन्यथा सामान्यः यः अर्थः भवद्भिः एतावता अवगतः तां तु अर्थं बुद्धौ तं तु अर्थं बुद्धौ स्थापयन्तु। अस्तु, आं तर्हि पूर्वस्मिन् शास्त्रे प्रवर्तमाने इदं नाम मोनुस्वारः इति शास्त्रे प्रवर्तमाने मय उयो वा इति शास्त्रम् असिद्धम् इत्यर्थः। तर्हि तद्दृष्ट्वा मोनुस्वारः इति दृष्ट्या तत्र वकारः एव नास्ति यदि तर्हि तद्दृष्ट्या तु अग्रे स्वरः एव अस्ति, वकारः नास्ति, तर्हि हलपर्कत्वमपि न लभ्यते, किञ्च मकारस्य स्थाने अनुस्वारोऽपि न भवति इति एष विषयः अस्माभिः ज्ञायते एव। समीचीनं, कथयति तत्र च अनुवृत्तपूर्वशब्देन नाम तत्र क्व मञ् उञो वो वा इति अनुवृत्तपूर्वशब्देन इतः प्राक्तनं त्रिपादिस्थं सपादसप्ताध्यायिस्थं च कृत्सनं सूत्रजालं विवक्षितम् इति। विवक्षितम् इति मोनुस्वारः इति विवक्षितम् इति मोनुस्वारः इति त्रैपादिकं शास्त्रं प्रति मय उयो वो वा इति शास्त्रस्य असिद्धत्वं निर्बाधम् इति। समीचीनं, पश्यन्तु, मय उयो वो वा इति अष्टमाध्यायस्य तृतीये पादे वर्तते। अतः तृतीयपादस्य 33 सूत्रं वर्तते। पूर्वत्र सिद्धं तु इति द्वितीयपादस्य तत्र प्रथमं सूत्रं भवति। अतः व्याख्यातुः पङ्क्तौ पुनः अवधानं कुर्वन्तु। कश्चन दोषः अस्ति वा इति मम भाति, नास्ति चेत् पश्यामः। तत्र नाम क्व मयो उयो वा इत्यत्रैव खलु चर्चा प्रचलति। तत्र नाम मयो उयो वा इत्यत्र अनुवृत्तपूर्वशब्देन इतः प्राक्तनं त्रिपादिस्थं नैव वाक्यं निर्दुष्टम् अस्ति। पुनः अवधानेन पश्यन्तु, यतः चकारः अग्रे योजितः वर्तते, पुनः त्रिपादी अपि परिगणिता, सपादसप्ताध्यायी अपि परिगणिता, निर्दुष्टं वाक्यमस्ति। पुनः पश्यन्तु, तत्र च अनुवृत्तपूर्वशब्देन नाम पूर्वत्रासिद्धम् इत्यतः पूर्व इति अनुवर्तते क्व मय उञो वो वा इति सूत्रं प्रति इतः प्राक्तनं त्रिपादीस्थं नाम तत्र मय उञो वा इत्यतः पूर्वं या त्रिपादी वर्तते अर्थात् द्वितीयः पादः अपि च इतः पूर्वं विद्यमानानि 32 सूत्राणि एवं किल तानि। तर्हि किं कथयति पुनः पश्यन्तु, तत्र च अनुवृत्तपूर्वशब्देन इतः प्राक्तनं त्रिपादिस्थं अन्वयः अग्रे वर्तते। कृत्सनं सूत्रजालं नाम त्रिपाद्यां विद्यते समग्रं यत् सूत्रजालं तद् कुतः प्राक्तनम् इत्यतः पूर्वं मय उयो वो वा इति सूत्रात् पूर्वं अपि च सपादसप्ताध्यायिस्थं कृत्सनं सूत्रजालं विवक्षितं केन पूर्वशब्देन, यतः तस्य अनुवर्तनम् अत्रापि वर्तते। विवक्षितम् इति मोनुस्वारः इति त्रैपादिकं शास्त्रं प्रति मय उयो वो वा इति शास्त्रस्य असिद्धत्वं निर्बाधं नाम तस्य असिद्धत्वं न भवति इति। शास्त्रस्य असिद्धत्वं निर्बाधं नाम तस्य असिद्धत्वे काचिदपि बाधा न भवति इति। असिद्धत्वं तु भवत्येव, निर्बाधं नाम निर्गता बाधा यस्मात् तन्निर्बाधम् इति। समीचीनं, नाम असिद्धत्वं भवत्येव नाम मोनुस्वारः इति सूत्रस्य दृष्टौ तत्र मय उयो वो वा इति सूत्रं न भवत्येव इति। अतः तत्र अपेक्षितं रूपं यद्भवति तस्य सिद्धिः भवति। किम् उक्तम् इत्यत्र मकारस्य स्थाने अनुस्वारो न भवति इति तत्त्वम्। एवं किल अग्रे कथयति अधिकारत्वेन इत्यर्थः न किं कथयति तेनेति इत्यतः आह किमाह तेनेति। अतः मूले द्रष्टव्यं तेन सूत्रार्थः कृतः खलु। तेन सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा तेन केन तेन अधिकारत्वेन न तु विधिसूत्रत्वेन इति। नाम तस्य विधित्वं नास्ति, विधिसूत्रत्वं नास्ति, नाम स्वतन्त्रविधिः सः न, परन्तु अधिकारः सः वर्तते इति। अग्रे कथयति परं शास्त्रम् असिद्धमिति। समीचीनं, तदेव वाक्यान्तरम् अस्माभिः दृष्टमेव। त्रिपाद्यामपि पूर्वं प्रति
परं शास्त्रम् असिद्धं स्यात् इति कथयति। अग्रे कश्चन विचारः उच्यमानः वर्तते। तादृशं वाक्यं पूर्वमपि गतपाठे अपि अस्माभिः किञ्चन चर्चितम् इति अहं स्मरामि। किं कथयति, असिद्धत्वञ्च अत्र नात्यन्ता सत्वं। नाम अत्र यद् असिद्धत्वं विद्यमानं वर्तते तद् असिद्धत्वम् अत्यन्तासत्वं नास्ति। नाम अत्यन्तम् असत्वम्, असत्वं नाम न सत्वम् असत्वं नाम सुतरां विद्यमानत्वम् एव नास्ति इति एतादृशम् असिद्धत्वम् अत्र न स्वीक्रियते। तस्य विद्यमानत्वं वर्तते भवति तद्, परन्तु व्याख्यातुः दृष्टौ तद् भवति। वयं तु तस्य सिद्धत्वं जानीमः, परन्तु शास्त्रेषु मिथः, शास्त्रेषु नाम सूत्रेषु, शास्त्रमित्यनेन सूत्रम् अपि व्यवह्रियते, सूत्राणां कृत्सनसमुदायोऽपि शास्त्रशब्देन व्यवह्रियते। अतः अत्यन्तासत्वम् अत्र असिद्धत्वं न, किन्तु कथयति, किन्तु तर्हि किं, पूर्वशास्त्रदृष्ट्या अनुपदमेव उक्तम् इति। नाम पूर्वशास्त्रदृष्ट्या एव अत्र तस्य अविद्यमानत्वम् इति स्वीक्रियते। नाम अस्माकीने, नाम ये वयं पठन्तः स्मः, अस्माकीने व्यवहारे अपि तस्य सर्वथा विद्यमानत्वं नास्ति इति नास्ति, परन्तु पूर्वशास्त्रदृष्ट्या एव तत्र असिद्धत्वम् अवगन्तव्यम्। अस्माकं दृष्ट्या तु सपादसप्ताध्यायी अपि वर्तते, त्रिपादी अपि वर्तते। शास्त्रे एव तत्र सपादसप्ताध्याय्याः दृष्टौ त्रिपादी नास्ति, अपि च त्रिपाद्याः दृष्टौ सपादसप्ताध्यायी तु अस्ति इति ह्यः एव स्फुटीकृतः विषयः। एवमेव त्रिपाद्यामपि पूर्वं प्रति परशास्त्रं नास्ति, परन्तु परं प्रति तु पूर्वं शास्त्रं सर्वम् अपि अस्ति। एवमेव अन्ते विद्यमानः यः अ इति वर्णः, तस्य अ इति वर्णस्य दृष्टौ सर्वापि अष्टाध्यायी अस्ति, सः एकः वराकः कस्यापि दृष्टौ नास्ति, न च सपादसप्ताध्याय्याः दृष्टौ अस्ति, न च त्रिपाद्याः दृष्टौ वर्तते। एवं किल, नाम इति अनुपदमेव उक्तं, नाम इति पूर्वं स्पष्टीकृतमेव ह्यः आरभ्य अस्माभिः, नाम गते पाठे अथवा गतप्रकरणे, अत्रैव गतप्रकरणे नाम पूर्वोत्तरासिद्धम् इत्यस्य व्याख्याने इदं स्पष्टतया उक्तं पूर्वम्। अग्रे अत्र कश्चन विचारः वर्तते, तस्य विचारस्य सः विचारः भवद्भिः श्रोतव्यः, तस्य विचारस्य पूर्णतया स्पष्टता कुत्र भविष्यति इति अत्र स्वयं व्याख्यात्रा वक्ष्यते। सः विचारः मुख्यः एव अस्ति, परन्तु सद्यः अस्माभिः केवलम् अस्माकं बुद्धौ अथवा अस्माकं मनस्सु तस्य विचारस्य बीजानि एव उत्पादनीयानि सन्ति। अधिकः बहु तत्र वृक्षः न वर्धनीयः अस्य विचारस्य, अन्यथा अत्र किञ्चित् ओवर्लोड् अपि स्यात् अथवा भ्रमः स्यात्। परन्तु व्याख्याता अपि तावदेव कुर्वन् अस्ति, नाम तेषां विचाराणाम् आरोपणमेव अस्माकं बुद्धौ कुर्वन् अस्ति, स्वयं च वदिष्यति। नाम तस्य विचारस्य अत्र गत्वा चर्चां करिष्यामः, तर्हि तत्र गत्वा अस्माभिः पौर्वापर्यसम्बन्धं संस्मृत्य तस्य विचारस्य स्पष्टता कर्तव्या भविष्यति। श्रूयतां तर्हि किं कथयति। परं शास्त्रम् इत्यनेन प्रक्रियाकौमुद्यादिग्रन्थोक्तं कार्यासिद्धत्वम् अप्रामाणिकम् इति ध्वनितम्। सूत्रार्थे परं शास्त्रम् इत्युक्तं, त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात् इति एतेन वचनेन भट्टोजिदीक्षितेन किं कृतं, तस्मात् पूर्वं रचिताः ये प्रक्रियाकौमुद्यादयः ग्रन्थाः वर्तन्ते तत्र कार्यासिद्धत्वम् एव अत्र वर्तते, शास्त्रासिद्धत्वं नास्ति। नाम शास्त्रस्य असिद्धत्वम् इदं न, परन्तु कार्यस्य असिद्धत्वम् इदं वर्तते इति तैः प्रतिपाद्यते। कैः प्रतिपाद्यते? कौमुदिकारादिभिः प्रतिपाद्यते। प्रक्रियाकौमुद्यादयः ग्रन्थाः, केचन ग्रन्थाः दीक्षितस्य वैयाकरणसिद्धान्तकौमुदी इत्याख्यात् ग्रन्थात् पूर्वं रचिताः वर्तन्ते। कदाचित् प्रसङ्गः विशिष्टः आयास्यति चेत् वयं येषां ग्रन्थानां विषये अपि चर्चां करिष्यामः। विशिष्टे प्रसङ्गे एव करिष्यामि। सद्यः तावत् इदमेव चिन्तयन्तु, प्रक्रियाकौमुदी ग्रन्थः केनचन रचितः, दीक्षितात् प्राक्तनः ग्रन्थः वर्तते, परन्तु समग्रः सः ग्रन्थः नास्ति। तस्मिन् ग्रन्थे कानिचन एव सूत्राणि वर्तन्ते, सर्वाणि अष्टाध्याय्याः सूत्राणि न वर्तन्ते। दीक्षितस्तु चतुरः,
तथा सिद्धान्तकौमुदीग्रन्थस्य निर्माणं कृतवान् यत् व्याकरणं पठितुं कोऽपि मम ग्रन्थं विहाय अन्यस्य ग्रन्थस्य स्पर्शमेव न कुर्यात्, मया सर्वमपि अत्रैव निवेशनीयं वर्तते इति। तथा तस्य वस्तुतः प्रभावः अपि जातः। तेन यावच्छक्यं समग्रम् अपि पाणिनीयवाङ्मयं स्वकीय अस्मिन् ग्रन्थे निवेशितं वर्तते। अतः एव नव्येषु काचित् उक्तिः प्रसिद्धा वर्तते, कौमुदी यदि पठिता वृथा भाष्ये श्रमः, कौमुदी यद्यधीता वृथा भाष्ये श्रमः, कौमुदी यद्यनधीता वृथा भाष्ये श्रमः इति किमपि अस्ति। कौमुदी यदि पठिता वृथा भाष्ये श्रमः, कौमुदी यद्यपठिता वृथा भाष्ये श्रमः। नाम कौमुदी यदि पठिता तदा भाष्यं पठनीयम् इति नास्ति। कौमुदी यदि न पठिता तर्हि अपि भाष्यं पठित्वा प्रयोजनं नास्ति। यथा कौमुदीं यदि न पठिष्यन्ति भाष्ये अवगमनं न भविष्यति। कौमुदी यदि पठितं तर्हि भाष्ये किमपि पठनीयम् इति न अवशिष्यते, सर्वम् अत्रैव वर्तते इति नव्यानां काचित् अवधारणा। प्राचीनाः तु दूषयन्ति। अस्तु, किमर्थं दूषयन्ति तत् सद्यः मास्तु, उचितः समयः यदा आगमिष्यति तदा कथयिष्यामि। भवतु नाम। अस्तु, तर्हि किं वयं तु अस्माकं तु विचारः प्रवर्तते खलु। कः विचारः इति चेत् तत्र परं शास्त्रं, नाम यः सूत्रार्थः कृतः, परं शास्त्रमसिद्धं स्यात् इति सूत्रार्थकरणेन प्रक्रियाकौमुद्यादिग्रन्थोक्तं कार्यासिद्धत्वम् अप्रामाणिकं ते कथयन्ति। ते परं शास्त्रमसिद्धं स्यात् इति न कथयन्ति, ते परं कार्यम् असिद्धं स्यात् इति कथयन्ति। कार्यस्य असिद्धत्वं ते स्वीकुर्वन्ति, शास्त्रस्य असिद्धत्वं ते न स्वीकुर्वन्ति। के? प्रक्रियाकौमुद्यादिग्रन्थानां रचयितारः केचन। अग्रे कथयति, कार्यासिद्धं पूर्वपक्षयित्वा, नाम कार्यासिद्धं पूर्वपक्षत्वेन स्वीकृत्य, नामधातुः वर्तते अत्र। कः? पूर्वपक्ष इति तस्य पूर्वपक्ष इति धातोः क्त्वान्तस्य ल्यबन्तः अयं प्रयोगः वर्तते। तद् नामधातुप्रकरणे स्पष्टीभविष्यति। नाम्नामपि धातुः निर्मीयते अस्माभिः। यथा कृष्ण इव आचरति, कृष्णति, तत्करोति, तदा चष्टे, एतादृशे अर्थे नामधातवः निर्मीयन्ते अस्माभिः। यथा वदामः खलु, भवान् तु अद्यत्वे नाम अद्यत्वे भवान् तु किं कञ्चन नामधातुं स्वीकृत्य वदामः खलु, अद्यत्वे भवान् तु बलायते इति किमपि वदामः खलु। नाम बलं कुर्वद्वर्तते भवान् अद्यत्वे, अथवा भवान् तु विद्वायते, अर्थात् भवान् तु विद्वान्वत् आचरन् वर्तते। एवं रीत्या तत्र विद्वद्वत् आचरन् वर्तते। एवं रीत्या नामधातवः उच्यन्ते अस्माभिः। अतः प्रकृते अयमपि नामधातुरेव अस्ति। कः? पूर्वपक्षयित्वा। अत्र पूर्वपक्ष इत्यस्यैव नामधातु। तत्र नामधातोः अर्थे कः प्रत्ययः? नाम अस्य नाम्नः नाम शब्दरूपस्य धातुत्वं कर्तुं कः प्रत्ययः विहितः, का प्रक्रिया, तत्सर्वम् अग्रे पठिष्यते। सद्यः अत्र मया भवतां कृते सामान्येन उच्यते। तर्हि किम् अस्माकं प्रकृतमनुसरामः। कः प्रसङ्गः प्रचलति? कार्यासिद्धत्वं पूर्वपक्षयित्वा शास्त्रासिद्धत्वस्य एव अत्र सूत्रे असिद्धवदत्राभात् इति सूत्रे च भाष्ये सिद्धान्तितत्वात्। नाम भाष्ये तथा सिद्धान्तः उक्तः वर्तते। कः सिद्धान्तः? नाम भाष्ये अत्र सूत्रे नाम पूर्वत्रासिद्धम् इत्यस्मिन् सूत्रे तत्र अत्र कार्यासिद्धत्वम् एतेन भवति, कार्यस्य असिद्धत्वं भवति वा शास्त्रस्य एव असिद्धत्वं भवति वा एतेन सूत्रेण, केन सूत्रेण? पूर्वत्रासिद्धम् इत्यनेन सूत्रेण इति तत्र पूर्वपक्षः कश्चन स्थापितः वर्तते। अस्तु, कार्यासिद्धत्वं स्वीकुर्मः इति भाष्ये पूर्वत्रासिद्धम् इत्यत्रैव महाभाष्यग्रन्थे पूर्वपक्षः कश्चन उत्थापितः। तदनन्तरं पूर्वपक्षयित्वा, नाम पूर्वपक्षम् उपस्थाप्य ततः शास्त्रासिद्धत्वस्य एव अत्र भाष्ये सिद्धान्तितत्वात्, नाम नैव
कार्यासिद्धत्वं न स्वीक्रियते, परन्तु शास्त्रासिद्धत्वं, शास्त्रगतम् असिद्धत्वम् एव अत्र वक्तव्यं भवति। कार्यगतम् असिद्धत्वं तु अत्र न वक्तव्यं भवति। कार्यगतम् असिद्धत्वं यदि स्वीक्रियेत तर्हि तत्र काश्चन आपत्तयः वर्तन्ते, समस्याः वर्तन्ते, ताः समस्याः मा भूवन्। अतः तासां निवृत्त्यर्थम् अत्र शास्त्रस्य एव असिद्धत्वम् उच्यते, यच्च सूत्रार्थे उक्तं शास्त्रं परं शास्त्रम् असिद्धं स्यात् इति एषः विषयः कथयति अत्र सूत्रे। अत्र सूत्रं नाम पूर्वोत्तरासिद्धम् इति सूत्रस्य व्याख्यानावसरे महाभाष्ये। अपि च असिद्धवदत्राभात् इति सूत्रे च, नाम असिद्धवदत्राभात् इति सूत्रस्य व्याख्यानस्य अवसरे च भाष्ये सिद्धान्तितत्वात्, तत्र एवं रीत्या सिद्धान्तः स्वीकृतः वर्तते, एवं रीत्या सिद्धान्तः प्रतिपादितः वर्तते इत्यर्थः। अग्रे कथयति शास्त्रासिद्धत्वकार्यासिद्धत्वयोः, नाम शास्त्रस्य यद् असिद्धत्वं वर्तते तस्य, कार्यस्य च असिद्धत्वं वर्तते तस्य फलभेदस्तु, नाम उभयोः कः फलभेदः? शास्त्रासिद्धत्वं स्वीक्रियते चेत् किं फलं, कार्यासिद्धत्वं स्वीक्रियते चेत् किं फलम्? उभयत्रापि यत् फलं लभ्यमानं वर्तते तेन इष्टसाधनं जायमानं वर्तते वा अनिष्टसाधनं जायमानं वर्तते वा इति एतदर्थं तु, नाम इति एतादृशः फलभेदस्तु शब्देन्दुशेखरे व्यक्तः, नाम तत्र व्याख्यातः इत्यर्थः। शब्देन्दुशेखरः इति ग्रन्थः मुहुर्मुहुः उट्टङ्कयिष्यते केन? एतेन ग्रन्थकर्त्रा, केन? बालमनोरमाकारेण। कुतः? पूर्वमपि उक्तमासीत्, अधुना पुनः स्मारयन्नस्मि। बालमनोरमा इति ग्रन्थः लघुशब्देन्दुशेखरग्रन्थस्य सिद्धान्तान् अनुसरति। तत्त्वबोधिनी इति ग्रन्थः अर्थात् व्याख्याग्रन्थः भट्टोजिदीक्षितेन सिद्धान्तकौमुद्याः या व्याख्या लिखिता वर्तते प्रौढमनोरमा इति स्वयं, तं ग्रन्थम् अनुसरति। तत्त्वबोधिनी प्रौढमनोरमा ग्रन्थस्य 90% कापि पेस्ट् अस्ति, नाम तद्वत् अत्र पङ्क्तयः भवन्ति। शब्देन्दुशेखरे प्रौढविचारेषु, बालबोधनपरेषु विचारेषु न, प्रौढविचारेषु तत्र बालमनोरमायां शब्देन्दुशेखरस्य एव कापि पेस्ट् अस्ति। क्वचित् तु 100% कापि पेस्ट् अस्ति, क्वचित् तत्रत्याः विषयाः किञ्चित् इतस्ततः कृत्वा उक्ताः वर्तन्ते, सिद्धान्तशः वा उक्ताः वर्तन्ते। अर्थात् बालमनोरमा व्याख्या नागेशभट्टस्य प्रौढः यः वैयाकरणः तस्य रचितस्य ग्रन्थस्य लघुशब्देन्दुशेखरस्य सिद्धान्तान् आदाय बालमनोरमा व्याख्या तत्र रचिता वर्तते। नाम तं ग्रन्थम् एषा व्याख्या अनुसरति सिद्धान्तप्रतिपादने प्रौढसिद्धान्तानां च चर्चावेलायाम्। अतः तत्र एषः सर्वत्र ग्रन्थान्तम् एषः लकारार्थप्रकरणं यावत् व्याख्यानं लिखितवान् अस्ति। कः? बालमनोरमाकारः। ततः स्वरवैदिकप्रकरणयोः व्याख्याम् एषः न लिखितवान्, तत्र कारणं तु द्रष्टव्यं। ततः परम् अनया एव शैल्या स्वरवैदिकप्रकरणयोः अपि व्याख्याता कश्चन जयकृष्णः इत्याख्यः आसीत्, प्रसिद्धः वैयाकरणः विद्वान्। तेन ततः अग्रे व्याख्या लिखिता वर्तते। तां व्याख्यां वयं तस्य जयकृष्णमहोदयस्य व्याख्याम् आदाय वयं वैदिकस्वरप्रकरणम् अग्रे पठिष्यामः। भवतु नाम। अस्तु, एवं तर्हि नाम एतादृशः फलभेदस्तु शब्देन्दुशेखरे व्यक्तः, तत्र उक्तः वर्तते। भाष्यस्य प्रामाण्यम् आदाय एव तत्र तादृशः फलभेदः उक्तः वर्तते। अग्रे कथयन् अस्ति, अस्माभिः कुत्र चर्चा करिष्यते तद्वदन् अस्ति। सद्यः बीजमेव उत्पादितवान् तावदेव। नाम शास्त्रासिद्धपक्षः कश्चन वर्तते, कार्यासिद्धत्वपक्षः कश्चन वर्तते। तयोः उभयोः शास्त्रासिद्धत्वपक्षः एव स्वीक्रियते इत्येव भाष्यसिद्धान्तः वर्तते। कार्यासिद्धत्वपक्षः तु न स्वीक्रियते। तत् कथं ज्ञातुं शक्यते? तत्र फलभेदः कः, का विप्रतिपत्तिः, तद् अस्माभिः कुत्र चर्चयिष्यते तद् अग्रे कथयन् अस्ति। पश्यन्तु, अस्माभिश्च स्वादिसन्धौ, अग्रे पञ्चसन्धयः पठिष्यन्ते। इतः परं परिभाषाप्रकरणं पठिष्यते, ततः परं पञ्चसन्धिप्रकरणं पठिष्यते। पञ्चसन्धिप्रकरणे अपि स्वादिसन्धौ, नाम स्वादिसन्धिः यत्र पठिष्यते तत्र मनोरथः इत्यत्र, मनोरथः इति रूपं साधयिष्यते। तत्र मूलव्याख्यावसरे
नाम मूलस्य व्याख्या यदा अस्माभिः करिष्यते तदवसरे नाम तत्समये एव हलन्तशब्दाधिकारे च नाम एकत्र तु मनोरथः इति उदाहरणस्य व्याख्यावसरे स्वादिसन्धौ अपरत्र क्व वदति हलन्तशब्दाधिकारे नाम शब्दाधिकारप्रकरणम् अस्माभिः पञ्चसन्धिप्रकरणात् परं पठिष्यते षड्लिङ्गप्रकरणमिति तदुच्यते तद् हलन्तशब्दाधिकारे च अदस् शब्दप्रक्रियाव्याख्यावसरे नाम अदस् इति यः शब्दः असौ अमु अमी इत्यादीनि रूपाणि यस्य शब्दस्य भवन्ति एतदिति शब्दस्य अर्थे यः शब्दः प्रयुज्यते तत्र अदस् शब्दप्रक्रियाव्याख्यावसरे चकारः पूर्वं योजितः हलन्तशब्दाधिकारे च नाम एकत्र तु सन्धिप्रकरणे अपरत्र शब्दाधिकारे अदस् शब्दप्रक्रियाव्याख्यावसरे प्रपञ्चयिष्यते तत्र एतस्य प्रपञ्चनं करिष्यते नाम व्याख्यानं करिष्यते विस्तरेण वयं तत्र कथयिष्यामः समीचीनम् अतः सद्यः तत्र शास्त्रासिद्धत्वं कश्चन विषयः भवति नाम शास्त्रस्य असिद्धत्वं कार्यासिद्धत्वं कश्चन पक्षः भवति तयोः मध्ये शास्त्रासिद्धत्वम् एव स्वीक्रियते यथा अत्र अर्थः कृतः एव वर्तते पूर्वं प्रति परं शास्त्रम् असिद्धम् इत्येव तत्र स्वीक्रियते न तु सूत्रैः विधीयमानं यत् कार्यं वर्तते तस्य कार्यस्य असिद्धत्वं वक्तव्यं न परन्तु समग्रस्य शास्त्रस्य एव अत्र असिद्धत्वं वक्तव्यम् इत्येव सिद्धान्तः तत्र भाष्यसम्मतः ऋषिपतञ्जलिसम्मतः वर्तते इति एतं विषयं सद्यः इतः पूर्वं बहवः विषयाः ज्ञातव्याः वर्तन्ते इति कथयन्नस्ति व्याख्याता परोक्षत्वेन अतः वयं मूले एव अग्रे स्वादिसन्धिप्रकरणे शब्दाधिकारप्रकरणे च तत्र अस्माभिः एतत् प्रपञ्चयिष्यते अतः तत्र विस्तरेण ज्ञास्यामः अस्तु तर्हि अवश्यं स्वयं व्याख्याता स्वयं तत्र स्मारयिष्यति परन्तु अस्माभिः तत्र गत्वा तत्र विचारपठनसमये अत्रत्यः विचारः सर्वोऽपि अस्माकं स्मृतः स्यात् पूर्वत्रासिद्धम् इत्यत्र किं कान्सेप्ट् अस्ति तत्सर्वमपि बुद्धौ स्यात् ततः परमेव शास्त्रासिद्धत्वं नाम किं कार्यासिद्धत्वं नाम किम् उभयोः मध्ये शास्त्रासिद्धत्वमेव स्वीकर्तव्यम् इति विषयः तत्र गत्वा तदैव स्फुटः भविष्यति नान्यथा अस्तु तत्र यदा अयं विचारः आगच्छति तर्हि तत्रत्यविचारस्य आरम्भात् पूर्वम् अत्रत्यः विचारः यदि तावत्पर्यन्तं कदाचित् बुद्धेः अपसृतः स्यात् तर्हि अपि वस्तुतः नापसरिष्यति सूत्रान्नापसरिष्यति कुतः यदा मध्ये मध्ये पूर्वत्रासिद्धमिति सूत्रम् आदाय पर्याप्तः विचारः करिष्यते तावत्पर्यन्तम् अयं विचारः बुद्धौ सम्यक्तया उट्टङ्कितः भविष्यति कश्चन विस्मारयितुम् इच्छति चेदपि विस्मृतिं न गमिष्यति अतः चिन्ता मास्तु तथापि यदि कदाचित् विस्मृतिं गच्छति तर्हि अत्र आगत्य एकवारं पठनीयं रिक्ते काले उपविश्य पुनः तत्र चिन्तनं कर्तव्यं सर्वोऽपि स्पष्टः विषयः भवतु नाम अग्रे कथयति नाम एतावता किं वयं किमर्थम् एतत् सर्वं प्रपञ्चं चिन्तयन्तः स्मः पूर्वत्रासिद्धम् इति चेत् विचारः आरब्धः अस्ति कः प्रक्रियादशायाम् एषः अकारः विवृतः प्रयोगवेलायां तु संवृतः इति तत्र यः सिद्धान्तः आविष्कृतः तदर्थं खलु एतत् सर्वम् अयं सर्वोऽपि सद्यः यत्नः यद्यपि तस्य तद्व्याजेन अस्माभिः अन्यदन्यत् बहु किमपि अत्र श्रुतं ज्ञातं च हरेव इति किम् उक्तम् इति नाम त्रिपादीं प्रति सपासप्ताध्यायीं प्रति त्रिपादी असिद्धः भवति त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं भवति इति तद्व्याजेनैव अस्माभिः ज्ञातं परन्तु ज्ञातं अत्र सद्यः अनपेक्षितमासीत् इति तु न विस्मर्तव्यं कुतः इति चेत् तत्र अग्रे अस्य विचारस्य नितान्तं वर्तते काचित् अपेक्षा भवतु नाम किं कथयति तदेवं इति संवृतविधेः इति संवृतविधिः क्व अस्ति अष्टाध्याय्याः अन्ते अस्ति इति संवृतविधेः स्वप्राक्तनीं कृत्स्नाम् अष्टाध्यायीं प्रति एवं खलु नाम इत्यतः पूर्वं समग्रापि अष्टाध्याय्यन्त्र भवति खलु न वा कृत्स्नाम् अष्टाध्यायीं प्रति असिद्धत्वात् नाम तां प्रति एषः इदम् इति सूत्रं यच्च सूत्रं संवृतविधिः विधायकं वर्तते
तत्सूत्रम् असिद्धं वर्तते कां प्रति समग्राम् अष्टाध्यायीं प्रति कथयति अग्रे असिद्धत्वात् प्रक्रियादशायाम् अवर्णस्य ह्रस्वस्य विवृतत्वमेव एवं खलु नाम इत्यतः पूर्वं वृद्धिरादेच् इत्यतः आरभ्य सूत्रैः काचित् प्रक्रिया एव खलु विधीयते तत्रैव च तत्र अकस्सवर्णे इत्यपि अन्तर्भवति तच्च दण्ड आढकम् इत्यत्र सवर्णदीर्घं करोति सवर्णदीर्घं तदैव सम्भवति यदि सवर्णसंज्ञा तत्र अस्ति सवर्णसंज्ञा च तदैव भविष्यति यदा उच्चारणस्थानसाम्यं प्रयत्नसाम्यं च भविष्यति एवञ्च तस्यां प्रक्रियायां तत्र निर्वोढव्यायां तत्र तस्य अकारस्य संवृतत्वम् एव विधीयते एवं किल यतः विवृतत्वेन क्षन्तव्य संवृतत्वं न विवृतत्वम् एव विधीयते यतः तत्र अय्युण इत्यत्रैव विवृतत्वेन उपदेशः क्रियते सूत्रकारेण समीचीनं तदपि कथं ज्ञायते इति विधेः आरम्भेणैव ज्ञायते इदं तत्र प्रमाणं भवति कुतः यदि अयम् अकारः अय्युण इति सूत्रादारभ्य अथवा अय्युण इत्यस्मिन् सूत्रे विद्यमानः अकारः एव खलु कृत्सनायाम् अष्टाध्याय्यां प्रक्रियादशायां प्रवर्तते न वा प्रत्याहारमाध्यमेन अतः यदि तत्र विद्यमानः अवर्णः संवृतः स्यात् तर्हि अत्र आगत्य संवृतविधानस्य किं प्रयोजनं स्यात् अतः इति व्यवहारेण ज्ञायते नाम इतः पूर्वम् एषः विवृतः आसीत् शिक्षायां निर्दिष्टः संवृतत्वेन ह्रस्वः अवर्णः परन्तु अत्र अष्टाध्याय्यां विवृतः आसीत् अतः एव तस्य पुनः संवृतविधानं कृतम् अन्यथा संवृतविधानेन किं प्रयोजनमेव न भवति स्म एवं किल अतः किं कथयति कृत्स्नाम् अष्टाध्यायीं प्रति असिद्धत्वात् प्रक्रियादशायाम् अवर्णस्य ह्रस्वस्य विवृतत्वमेव नाम तस्य विवृतत्वम् एव भवति इत्यर्थः समीचीनं कथयति परिनिष्ठितदशायाम् एव संवृतत्वम् इति स्थितं परिनिष्ठितदशा का वर्तते रामः कृष्णः इति परिनिष्ठितं पदं वर्तते यद् अस्माभिः मुखेन व्यवहर्तव्यं वर्तते अथवा अनुजः अनुजः इत्यत्र अकारः एकः वर्तते जः इत्यत्र जकारात् परः अपरः च अकारः वर्तते तत्र प्रयोगः अस्माभिः मुखेन क्रियमाणः वर्तते अतः प्रयोगवेलायां तु एतौ उभौ अपि अकारौ संवृतौ एव अतः प्रयोगे अस्य संवृतत्वं स्यात् तदर्थम् इति विधानम् इदम् इति सूत्रं सर्वस्याः अपि अष्टाध्याय्याः दृष्टौ नास्ति एव इति कृत्वा एतेन विधीयमानं संवृतत्वम् अष्टाध्याय्याः दृष्टौ नास्ति अष्टाध्याय्याः दृष्टौ तु एषः विवृतः एव समीचीनम् अग्रे कश्चन विचारः इतोपि उच्यते एतत् सम्बद्धः एव यद्यपि परिनिष्ठितदशायां नाम रामः कृष्णः इत्यादि दशायां संवृतविधिः क्वचिदपि अस्मिन् शास्त्रे नोपयुज्यते एवं किल नाम परिनिष्ठितदशा या वर्तते परिनिष्ठितावस्था या वर्तते तस्यां यः संवृतविधिः अस्माभिः ज्ञायमानः वर्तते सः संवृतविधिः क्वचिदपि अस्मिन् शास्त्रे नाम अस्मिन् पाणिनीयशास्त्रे वृद्धिरादेच् इत्यतः आरभ्य अथवा अय्युण् इत्यतः आरभ्य इत्यतः पूर्वं नाम सः संवृतविधिः क्वापि न उपयुज्यते नाम परिनिष्ठितदशायाम् अपि विद्यमानः यः अवर्णः अस्माभिः यः संवृतत्वेन व्यवह्रियमाणः वर्तते सः परिनिष्ठितदशायां तत्र अस्मिन् शास्त्रे न क्वापि उपयुज्यते प्रयोगः एव नास्ति तथापि कथयति तथापि परिनिष्ठिते संवृतविधिबलात् संवृतत्वेन ज्ञाने सत्येव प्रयोगार्हता इति कल्प्यं नाम अस्तु शास्त्रे नास्ति तथापि तत्र यत् परिनिष्ठितं वर्तते परिनिष्ठितत्वं यद् वर्तते नाम परिनिष्ठितत्वं नाम कृतसन्धिकार्यं वा अथवा तस्य प्रकृतिप्रत्ययोः कृतः कश्चन संस्कारः यः रामः कृष्णः इत्यादिवत् अस्माकं पुरतः लभ्यमानः वर्तते इति
न रामः कृष्णः इति रामः इत्यत्र अकारात् सुप्रत्ययः विहितः अकारान्तात् तत्र विद्यमानः अकारः प्रक्रियादशायां नास्ति संवृतः विवृतः एव अस्ति एवं खलु यथा दण्डाढकम् इत्यत्र नाम परिनिष्ठितावस्था प्राप्ता चेदपि तत्र तस्य संवृतत्वं नास्ति विवृतत्वमेव नास्ति विवृतत्वमेव वर्तते तदैव उक्तं यद्यपि परिनिष्ठितदशायां संवृतविधिः क्वचिदपि अस्मिन् शास्त्रे नोपयुज्यते शास्त्रे न तु व्यवहारे इति न तु प्रयोगे इति चिन्तयन्तु तथापि परिनिष्ठिते नाम परिनिष्ठितं यत् सम्पन्नं कृष्णः रामः इत्यादि यत्किमपि संवृतविधिबलात् नाम संवृतविधिः यः विहितः केन इत्यनेन सूत्रेण संवृतत्वेन ज्ञाने सत्येव नाम संवृतत्वेन यदा ज्ञानं भवति ओह् एषः वर्णः संवृतः वर्तते इति प्रयोगार्हता इति कल्प्यं नाम संवृतत्वेनैव तस्य प्रयोगार्हता वर्तते नाम परिनिष्ठिते सम्पन्ने परिनिष्ठितत्वात् संवृते सम्पन्ने ततः परमेव तस्य प्रयोगः अस्माभिः कर्तव्यः नाम ह्रस्वस्य अकारस्य संवृतविधानानन्तरमेव अथवा संवृतः अयम् अस्ति इति ज्ञानात् परमेव तस्य प्रयोगार्हता अन्यथा प्रक्रियादशायां यथा सः अकारः विवृतः वर्तते तद्वदेव तस्य वयम् अनुकरणं कुर्वन्तः प्रयोगं यदि कुर्मः तर्हि सः प्रयोगः अनिष्टः स्यात् दुष्टः च स्यात् कृष्णः इति न स्यात् कृष्णाः इति वक्तव्यं स्यात् विवृतत्वेन तस्य उच्चारणं कर्तव्यं स्यात् रामः इति न स्यात् रामाः इति स्यात् यदि वयं प्रक्रियादशायां यथा विद्यमानः अस्ति सः ह्रस्वः अवर्णः विवृतः तद्वदेव यदि तं स्वीकुर्यामः अभिप्रायः अत्र पङ्क्तेः अयमेव वर्तते नाम प्रक्रियादशायां तु शास्त्रे अस्य क्वापि तत्र संवृतत्वं नास्ति नाम व्यवहारे एव अस्य व्यवृतत्वं वर्तते संवृतत्वं वर्तते व्यवहारे च संवृतत्वेन एव प्रयोगः कर्तव्यः संवृतत्वेन एव अस्य प्रयोगं कर्तुम् अर्हता भवति इति तत्र संवृतत्वस्य अस्माभिः प्रयोजनम् अत्र अवगन्तव्यम् इति अग्रे कथयति संवृतयोः उच्चारणभेदः वा कल्प्यः इत्यलं बहुना नाम विवृतस्य किञ्चन उच्चारणं भवति पृथक् संवृतस्य च उच्चारणं भवति किञ्चन पृथक् संवृतस्य उच्चारणसमये मुखस्य तत्र तथा मुखे विद्यमानानां तथा उच्चारणस्थानानां विस्तारः न जायते विवृतस्य तु उच्चारणसमये तत्र विस्तारः भवत्येव इति एतादृशः भेदः वा तत्र कल्पनीयः एवं किल अतः एतावान् विषयः तत्र भवति अस्माकं स्पष्टः यत् तत्र एषः यः अकारः वर्तते सः प्रक्रियादशायां विवृतः प्रयोगवेलायां संवृतः भवति एवञ्च बाह्यप्रयत्नसम्बद्धः अपि सर्वः विचारः अत्र अस्माभिः विचारितः भवति एतावन्तं विचारं भवन्तः पश्यन्तु आत्मसात् कुर्वन्तु अस्मिन् विचारे यदि क्वापि शङ्काः स्युः भवन्तः निश्चयेन वैयक्तिकरूपेण सम्पर्कं कर्तुं शक्नुवन्ति अथवा विदुषः प्रष्टुं शक्नुवन्ति अथवा एकवारेण यदि अवगमनं न भवति वारं वारं पठनीयं वारं वारं पठित्वा विषयस्य तत्र स्पष्टता कर्तव्या भवति इति अत्रैव वयम् अद्यतनपाठस्य उपसंहारं कुर्मः एवञ्च चतुर्विंशः पाठः एषः संज्ञाप्रकरणस्य समाप्तः भवति मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः।